सर्वार्थविश्चितसाधनं श्रीमन्महागणाधिपतये नमः। ओम भद्रं कर्णेमि शृणुयात्मासनित्यं कृतं वच्मि सत्यं वच्मि अवतु माम् अवक्तारम् अवश्रोतारम् अवाधातारम् अवाधातारम् अवाञ्चमान् शिष्यम् अपच्छात्तादव पुरस्तादवदोत्तारादव दक्षिणामयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दस्य त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जयजं तत्त्वजायते सर्वं जयजं त्रयमैषधि सर्वं जयजं त्रैवत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः रक्तं लम्बोदं शूर्पकर्णकं रक्तवासं रक्तगन्धः नित्याङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जत्कालमच्युतमार्गस्य पुरुषात् परम् एवं ध्यानोच्यं स योगिनां वरः ॐ नमो राधपदे नमो गणपदे नमो प्रक्षं यो रावणीर्वीं स्वस्तिरस्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्तिगादिवेशनं शन्नोऽस्तुतिपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहना भवतु सह